नमस्ते। नमो नमः नमः सर्वेभ्यः। मङ्गलाचरणं कुर्मः। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः स श्रिये चामृताय च। अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य प्रथमस्य स्वर्गवर्गस्य अस्माकं क्रमे 63तमः पाठः गतपाठः प्रवृत्तः। 64तमः च श्लोकः अस्माभिः पठितः। तत्र पञ्च वेगस्य नामानि रंहस्तरसीतुरयस्यदः जवः इमानि पठितानि। ततः शीघ्रस्य एकादश नामसु कानिचन नामानि पठितानि। अथ शीघ्रं त्वरितं लघु क्षिप्रमपरं क्षिप्रमरं द्रुतम् इति क्षिप्रम् अरं द्रुतम् इमानि शीघ्रस्य एव नामसु। तत्र कानिचन नामानि अद्य इतोपि अग्रे पठनीयानि सन्ति अवशिष्टानि। ततः निरन्तरस्यापि कानिचन पर्याय नामानि अस्माभिः अद्य पठितव्यानि वर्तन्ते। एवञ्च तत्र हम्म, चतुष्षष्टितमः पाठः अपि च पञ्चषष्टितमः श्लोकः अद्य अस्माभिः पठनीयः अस्ति। अहम् अचिरेण फलकम् अधुना दर्शयामि। आ, सत्वरं चपलं तूर्णम् अविलम्बितमाशु च इत्यादि इति एषा पङ्क्तिः अस्माभिः तत्र पठनीया अस्ति। क्षणमेकम्। हम्म, आ, अत्र तर्हि अत्र लेखनीं स्वीकरोमि। अस्तु। हा, तर्हि अत्र वयं पश्यन्तः स्मः। सत्वरं तूर्णम् अविलम्बितम् आशु च इति अत्र किं कथयति। सत्वरं सः त्वरया इति वर्तते। अत्र तदेव सः त्वरया सत्वरं यथा सः हरिणा सहरि बहुव्रीहि निर्मीयते खलु। तद्वत् सहस्य स इति आदेशः वोपसर्जनस्य इति तत्र पठ्यते। त्वरा सः त्वरा सः त्वर सः त्वर तदेव गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वः भवति। त्वरा इत्यस्य त्वर इति भवति। ततः अव्ययं भवति। एतत् अव्ययीभावे निष्पन्नम् अव्ययम्। अतः सत्वरम् इति अत्र साधनीयं वर्तते इति तु अभिप्रायतः उक्तं स्यात्। तर्हि शीघ्रं शीघ्रकरणे त्वरा भवत्येव खलु। अतः सत्वरम् इति वदामः। अग्रिमः शब्दः तत्र भवति अ, चपल चुपमन्दागतौ चपलः। चपल चपल चपलशब्दस्य विषये तत्र कथयति चोपति इति कथयति। महोदय, चपलम् इति नास्ति वा? चपलः अस्ति वा? चपलं चपलं तर्हि तत्र चपलः इति दत्तं पुस्तके। कुत्र दत्तः। हा, तदग्रे भिन्न अर्थे पठिष्यामः। आदौ चपलम् इति साधयामः पश्यामः। आम्, तर्हि चोपति इति कथयति। चोपति इत्यत्र धातुः अस्ति चुप् मन्दायां गतौ। तो हा, तर्हि चुप् धातु हिन्द्यामपि वदामः खलु। चुप् रहतुम् अर्थात् भवतः गतिं मन्दां करोतु इति विवक्षा। यद्यपि तत्र न भवति, तत्र न कीप् सैलेण्ट्। अस्तु, भिन्नार्थः तत्र। अत्र चुप् मन्दायां गतौ इति धातोः चुपेरच्चोपधायाः इति। चुप् धातौ यः उकारः अस्ति तस्य स्थाने अकारादेशः भवति इत्येकः विषयः। किं जातं चप्। अपि च कल प्रत्ययः भवति। कल इत्यस्य अल अवशिष्यते। कित् अस्ति एषः प्रत्ययः। कित्वात् लघुपदगुणः न भवति। अतः अन्यथा चोपलः इति स्यात्। अतः चपलः इति भवति। अग्रे किं कथयति। आ, चपलम् इति शीघ्रार्थे पठितं। चपलः पारदे पारदार्थे अपि भवति। मीनार्थे भवति। चोरकार्थे भवति। प्रस्तान्तरार्थे अपि भवति। एषु एषु अर्थेषु पुल्लिङ्गे अपि श्रूयते चपलः। सम्यक्।
चपला इत्यर्थे कमला, विद्युत, पुंश्च, पुंश्चली पिप्पलीषु च। पुंश्चली का स्यात् द्रष्टव्यम्, कोशान्तरं द्रष्टव्यम्। अपि च पिप्पली इत्येतेषु अर्थेषु कमला इति स्त्रीलिङ्गेऽपि प्रयुज्यते। नपुंसकं तु शीघ्रे, यद् वयं पठन्तः स्मः शीघ्रार्थे, तत्र तु नपुंसकलिङ्गम् एव भवति। नपुंसकं तु शीघ्रे स्यात् वाच्यवत्, वाच्यवत् तरले चले। नाम तरलं यदि किमपि चलं वर्तते, तादृशे अर्थे वाच्यवतस्य लिङ्गं ज्ञेयं, नाम विशेष्यवत् ज्ञेयम् इति। सम्यक्। महोदय, तत्र कमला इत्युक्ते शीघ्रं वा? किमस्ति तत्र? चपला कमला इति उक्तं किल? कमला नाम लक्ष्म्याः अपि नाम अस्ति वा इति, अपि च ओ, विद्युत्। अस्तु अस्तु। तत्र कमलं बहवः तु शब्दाः चपलं। तादृशाः स्युः येषाम् अर्थः सद्यः न ज्ञायते, अग्रे ज्ञास्यते। यथा पुंश्चली, पिप्पली, अस्तु अस्तु। विद्युत्। नाम एते ये शब्दाः सन्ति, एतेषु अर्थेषु चपरशब्दः स्त्रीलिङ्गे तावन्ततयापि प्रयुज्यते इति। तत्र मेदिनीकोशस्य एषा पङ्क्तिः अत्र प्रदत्ता वर्तते। सम्यक्। अस्तु। अ, अग्रे अस्ति तूर्णम् इति तत्र श्लोके। तूर्णं साधितम् अस्माभिः गते पर्याये। त्वरितं तूर्णम् इडागमस्य विकल्पेन रूपद्वयं भवति स्म, तद् गते पर्याये चर्चितम् अस्ति, तत्रैव पश्यन्तु। अग्रे अस्ति अविलम्बितम् इति। तत्र कथयति विलम्बते स्म। हा, तर्हि बि उपसर्गपूर्वकलवधातोः लबि अवस्रंसने इदित धातुः अस्ति। नुम् भवति, अनुस्वारः भवति, मकारः मध्ये आगच्छति अनुस्वारस्य स्थाने। ततः अकर्मकत्वात् कर्तरिक्तः। गत्यर्था कर्मकश्लिशशिंस्थः सवसजन रूहजरितिभ्यः च इति सूत्रेण तत्र कर्तृर्थे क्तप्रत्ययः भवति। तत्र पठितेभ्यः धातुभ्यः तर्हि विलम्ब त इडागमः लम्बित विसर्गः विलम्बित। नया समासः न विलम्बितः अविलम्बित न विलम्बितम् अविलम्बितम् इति। न, यत्र विलम्बः न भवति, झटिति इति सम्पाद्यते, तत् अविलम्बितम् इति भवति इति भावः। अग्रे मुकुटखण्डनमस्ति, तत् त्यज्यते। आशु च, अश्नुते, अशु व्याप्तौ इति धातोः कृवापाजि इत्यादि सूत्रद्वारा उणादिसूत्रं भवति उण्। हम्म, उणादि, उणादिषु प्रथममेव सूत्रम्। अश् उण्, उणः उ अवशिष्यते, अश् उ, उपधः वृद्धिः, आश् उ आशु, नाम शीघ्रम्। आशुस्तु व्रीहि शीघ्रयोः। अच्छा, एवमपि अस्ति। हैमकोशे तस्य पुल्लिङ्गाः अपि व्यवहारः दृश्यते। आशुः तु व्रीह्यर्थे अपि भवति, शीघ्रार्थे अपि भवति इति एकादश नामानि शीघ्रस्य सन्ति। सम्यक्। आं महोदय। हा, इदानीम् अग्रे किम् अस्ति इति चेत् निरन्तरस्य नामानि पठामः। तत्र निरन्तरनामसु सततम्, अनारतम्, अश्रान्तम्, सन्ततम्, अविरतम्, अनिशम्, नित्यम्, अनवरतम्, अजस्रम् इति एतावन्ति निरन्तरस्य नामानि सन्ति। वयम् अद्य प्रथमां पङ्क्तिम् अत्र पठामः। सतता नारता शान्ता सन्तता विरता निशम्। एवं पाठः कर्तुं शक्यते। तत्र सततम् इत्यस्य कथ्यते सन्तन्यते इति, तनुविस्तारे। यत्किमपि कार्यं नैरन्तर्येण करणीयं भवति, नाम सः तद् एकप्रकारेण, सः एकप्रकारेण विस्तारः एव अस्ति। अतः सम उपसर्गपूर्वकात् तनुविस्तारे इति धातोः क्तप्रत्ययः भवति। सम्यक्। सं तन् ता, तथा अनुदात्तोपदेशमनितनोत्यादिनां लोपझलिङ् इति इत्यादि सूत्रद्वारा नकारस्य लोपः भवति। सं त न, एकक्षणं हा, एतत्तु धातोः नकारस्य लोपः कृतः, येन सम् एतस्य मकारस्यापि लोपः भवति, तदर्थं वार्तिकम् अस्ति। समो वा हितततयोः, हितशब्दे परे।
ततशब्दे च परे। अत्र अस्माकं हितशब्दप्रसङ्गः तु नास्ति, तत लब्धम् अस्ति। तनधातोक्तप्रत्ययं कृत्वा न लोपं च कृत्वा तत इति शब्दः लब्धः खलु। अतः सम तत इति स्थिते सम् इत्यसमकारस्य लोपः जातः, स तत इति रूपं सिद्धम्। एकक्षणं मया रिकार्ड् आन् कृतमस्ति खलु, सम्यक्। सततम् इति जायते। पक्षे सन्ततम् इत्यपि भवति, अग्रे साधयिष्यते। सन्ततम् इत्यत्र पुनः व्युत्पत्तिः न वक्ष्यते, तत्र भेदः एषः एव अस्ति यत् हितततयोः इत्यनेन मकारस्य यत्र लोपः न भवति तत्र सन्ततम् इत्यपि भवति मकारस्य अनुस्वारं कृत्वा। सम्यक्। अग्रे किम् अस्ति? अग्रे यदस्ति तदस्ति अनारतम् इति। तत् महोदय अत्र, क्षम्यतां महोदय, हम्म अत्र सन्त्यते स्मः हम्म इति सप्रत्ययान्त महोदय, अत्र शब्द साधिता हाँ, अ, अ, कारकं किं? कारकं तु भावे इति प्रयोगे न? हाँ हाँ, भावे प्रयोगे भावप्रयोगः एव सन् स्यात्। एतत् सूत्रं किम् अस्ति 3472? सूत्रं तु महोदय तत्र अकर्मक धातु अपि च केचन अन्य धातवः गत्यर्थः ये कर्मक इत्यादि सूत्रमस्ति वा? आम् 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 महोदय। तर्हि तेन तु कर्तृक्तप्रत्ययः भवति इत्युच्यते। किन्तु परन्तु तदेव महोदय, अत्र पादटिप्पणी अस्ति, भावेक्तः इति मुकुटः। वस्तुतः भावेक्तः एव युज्यते अत्र, कर्तृक्तः न युज्यते। यदि श्लिशुषि इत्यनेन क्तप्रत्ययः उक्तः अस्ति तर्हि तत् न सम्भवति। तत् नाम सन्ततं, सन्ततम् इति कर्ता न भवति खलु। सा तु एका नैरन्तर्येण जायमाना क्रिया वर्तते, निरन्तरक्रियात्वं तत्र विवक्षितमस्ति। अतः मुकुटेन सम्यगेव उक्तमिति मम भाति। सम्यक्। सम्यक् महोदय, पुनः पुनः अहं चिन्तयामि तनु इति सकर्मक धातु, हम्म। अतः महोदय तथा तत्सूत्रम् तत् न भवति, अकर्मक। तत्तु हा, सकर्मकः अस्ति चेदपि कर्मणः अविवक्षया तद्भावे अपि सम्भवति। अस्तु अस्तु। हा, तत्तु अस्माकम् अर्थः कथम् अपेक्षितः अथवा कस्य अर्थस्य युक्तिः अस्ति तत्र कथञ्चिदपि अर्थः लभ्यन्ते। सर्वेपि कृतप्रत्ययाः भावे अपि भवन्ति, कर्तरि अपि भवन्ति, कर्मणि अपि भवन्ति। क्षन्तव्यः, कृतप्रत्ययः भावे अपि भवति, कर्मणि अपि भवति, कर्तरि अपि भवति। तत्र सकर्मकात् धातोक्तप्रत्ययः विहितः चेत् कर्मणि, अकर्मकात् विहितश्चेत् भावे, सकर्मकात् कर्तरि अपि भवति, अकर्मकात् कर्तरि नाम अस्ति उत्सर्गापवादव्यवस्था महती अस्ति। तदर्थं कौमुदी इतोपि सूक्ष्मतया द्रष्टव्या भवतु। अग्रे अश्रान्तम् आङ्पूर्वः रमिः विरामे। नाम आङ् उपसर्गपूर्वकः रम् धातुः यः अस्ति सः विरामार्थे अस्ति। आरम्। सम्यक्। तर्हि अविद्यमानम् आरतं यस्मिन्, तर्हि आङ् उपसर्गपूर्वकः रम् धातोः एतेन क्तप्रत्ययः अत्र गृहीतः अस्ति। तदेव न न न उक्तं वर्तते, परन्तु अस्माभिः अवगन्तव्यम्। आङ् उपसर्गपूर्वकात् अनारत इति वा महोदय? आम्, न न न न क्षन्तव्यम्, अश्रान्तमस्ति खलु अग्रे। न न, अनारताश्रान्त सततम् अनारत अनन्तरम् अनारतम् अस्ति। सम्यक्। अनारतं अनारत नाम अनारतं तदेव। तदेव तदेव अस्ति। तर्हि आङ् उपसर्गपूर्व रम धातोः कृतप्रत्ययः आ रम् त। कृतप्रत्ययः पश्यन्तु केन, भूते वा कर्मणि वा। आ रम् त इति स्थिते तदेव अनुनासिकलोपः, अनुदात्तोपदेशो वनतितनोत्यादिनां। न न, तेन तु न लोपः भवति, अनुनासिकलोपः अत्र द्रष्टव्यः केन, रतः। हम्म। अनुनासिकस्य किञ्जलो इति सूत्रेण। अनुनासिकस्य कुज्झलोः क्ङिति, क्त क्त क्ङित् अस्ति खलु। हा। अतः मकारस्य लोपः आरत, आरत इति जातं खलु, आरतम् इति जातम्। अविद्यमानम् आरतं यस्य, नाम विरामः नास्ति अत्र। आरतं नाम किं? विरतम्।
विरामयुक्तम् तादृशः विरामः न भवति अत्र अविद्यमानम् आरतम् आरतं नाम विरामः नास्ति अतः एतद् अनारतम् इत्युच्यते न आरतम् अनारतं तस्मान् नुडिहलः इत्यनेन नुडागमः भवति न लोपो नयः तत्सर्वं भवन्तः जानीयुः एव सम्यक् अश्रान्तम् तत्र किं कथयति श्रमु तपसि खेदे च तपोर्थे खेदार्थे च श्रमधातुः भावयुक्तप्रत्ययः अनुनासिकस्य इति दीर्घः नाम श्रम् इत्यत्र अकारस्य दीर्घः भवति श्राम त मकारस्य अनुस्वारः नकारः शान्त इति सिद्धम् अविद्यमानं शान्तम् अत्र अत्र शान्तिः न भवति नैरन्तर्यं भवति थकने का तो कोई काम ही नहीं बस निरंतरता निरंतरता अतः अश्रान्तम् इति वदामः हैं जी अग्रिमम् अस्ति सन्ततं वस्तुतः श्लोकक्रमे तत् साधितं पूर्वं ततः अस्ति अविरतं तत् कथयति नास्ति विरतम् अस्य विरतशब्दः आरत् इति शब्दवत् साधनीयः तत्र आङ् उपसर्गः तत्र विउपसर्गपूर्वकात् रमधातोक्तप्रत्यये विरतशब्दः सिद्ध्यति अविद्यमानं विरतम् अस्य इति अविरतं नास्ति इति तु अभिप्रायतः उक्तं वस्तुतः अविद्यमानं विरतम् इत्येव विग्रहः करणीयः बहुव्रीहि भवति नयोस्त्यर्थानां वाचो वाचोत्तरलोपः इत्यनेन अत्र बहुव्रीहि समासः अवगन्तव्यः अविरतम् ततः अनिशम् अनिशमिति विषये किं वदति निशाव्यापारराहित्यम् उपचारात् नाम निशा इति वस्तुतः निशा अनन्तरम् अत्र स्पेस् कर्तव्यं तदनन्तरं वाक्यसङ्गतिः भवति निशा अर्थात् व्यापारराहित्यं भवति निशायां क्रिया न भवति कापि इति सामान्यतया नाम भूतानि तदा निद्रां कुर्वन्ति शेरते उपचारात् लक्षणया एवम् अर्थः स्वीक्रियते उपचारः नाम लक्षणं नास्ति निशा अस्मिन् नाम व्यापारराहित्यं न अत्र भवति व्यापारः नाम क्रिया व्यापारः एव अत्र भवति अतः अनिशं भवति किं निरन्तरं निरन्तरस्य नामान्तरम् एतदस्ति अनिशम् इति सम्यक् तर्हि पञ्चषष्टितमः श्लोकः अत्र सम्पन्नः वदन्तु अद्यतनपाठमादाय कापि शङ्का जिज्ञासा भवताम् सततं समाप्तं महोदय हाँ अद्य जी महोदय प्रथमं अद्य शब्द अद्य सततं समाप्तं महोदय इति सततं समाप्तं शीघ्र पाठः हाँ सततं न सततं तु महोदय निरन्तरं प्रथमं हाँ जी वदतु तर्हि शीघ्रं त्वरितं लघु शीघ्रं प्रथमं शब्दं सत्वरं समाप्तम् इति वदतु प्रथमं सत्वरं सत्वरम् इति हाँ जी वदतु महोदय सत्वरम् इति शब्दं पुनः इति शब्दं सत्वरम् इति शब्दं पुनः पुनः महोदय प्रतिपादयतु सः त्वरया वर्तते इति को अर्थः सः त्वरा त्वरया त्वरा नाम वर्तते तत्र शैघ्र्यम् इत्येव शीघ्रस्य भावः त्वरा किञ्चित् कश्चन सूक्ष्मः भेदः स्यात् त्वरा त्वरा इत्यस्य कः अर्थः वेगः त्वरा नाम वेगः वेगेन सह भवति यत् तत् सत्वरम् इति भावः सम्यक् तत्र वेगस्य शब्देषु त्वरितम् इति सत्वरम् इति आगच्छति वा महोदय तत्र आम् त्वरितम् इति शब्दः पठितः अस्ति किल आम् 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 शीघ्रं त्वरितं लघु क्षिप्रम् अरं द्रुतम् इति पठितम् अतः सत्यं तत्र सत्वरम् इत्युक्ते वेगः एव भवति वा अन्यः अर्थः अपि भवति वा न न न सत्वरं नाम शीघ्रं त्वरा नाम वेगः शीघ्रमेव भवति परन्तु अ, अस्तु परन्तु अत्र किमर्थं तत् पृथक्तया दत्तं किं पृथक्तया दत्तं सत्वरं चपलं अन्य पर्यायशब्दः अस्ति 65 अतः श्लोके दत्तम्
हरि ओम्। हाँ श्रूयते परन्तु चपलार्थे दत्तं किल सत्वरं चपलम् इति उक्तं किल महोदय। सत्वरं चपलम्। किमर्थं तत्र चपलेन सह तत्र नैव, योजितम् अस्ति तत्र तत्र। सत्वरं चपलम् एते पर्यायशब्दाः सन्ति शीघ्रस्य। सत्वरं को अर्थः शीघ्रं, चपलं को अर्थः शीघ्रं। ओ त्वरा एवं वा वेगः। अस्तु। त्वरा कः? हम्म, त्वरा इत्यस्य को अर्थः वेगः। अस्तु अस्तु। वेगनामानि पूर्वं पठितानि खलु। रंहस्तरसीतु रयस्यदः जवः। त्वरा इत्यपि वेगः भवति। कल्पद्रुमं पठन्ति चेत् तदा तत्र ज्ञायते। वेगः शीघ्रम् इत्यनयोः भेदः गतपाठे चर्चितः खलु मान्यः। आम् आम्। तर्हि त्वरया सह वर्तते सत्वरम्। भवती यत् पृच्छति यत् सत्वरम् इत्यनेन सह चपलम् इति किमर्थं दत्तम् अथवा चपलम् इत्यनेन सह सत्वरम् इति किमर्थं दत्तम् इति चेत् एते तु पर्यायशब्दाः सन्ति खलु, अतः दत्ताः न वा? अस्तु महोदय अस्तु। आम् आम्। महोदय वद। महोदय चुप अ, हाँ। चपलम इति चुप इति चुप। हाँ। धातु वद। चुप् चुप हाँ, वद। चुप इति एव दत्तं महोदय चोपति इति अग्रे चुप मन्दायां गतो चुप् इति धातु। तदा आ, उक्तवान् खलु अहं। नमो। मन्दायां गतो महोदय हिन् चुप हिन् इति मन्दायां गति इत्यर्थे आम्। किन्तु चपल इति शीघ्रता इत्यर्थे महोदय कथं विपरीतार्थः कल इति प्रत्ययेन प्रभावः न न न तत्र तथा मन न न न धातूनाम् अनेकार्थत्वम्। न चपलः इत्यत्र चुप् इति अस्ति खलु। आमाम्। चपलः इति शीघ्रम् इत्यर्थः खलु। आम् तर्हि चञ्चल चपल। तर्हि अत्र अत्र शीघ्रं कथं? धातोः अर्थः तु मन्दायां गतौ इति अस्ति खलु इति सः कथयति। तर्हि शीघ्रम् इत्यर्थः कथम् आगतः? सम्यक्। तर्हि चुप् चुप् मन्दायां गतौ इति अर्थे अपि अस्ति न महोदय। मन्दायाम् अपि अस्ति गतौ इति अर्थे अपि अस्ति किल। न न न न तथा न। तथा चेत् च इति योजयेत् सः। मन्दायां गतौ च तथा नास्ति। गतौ इत्यस्य एव विशेषणमस्ति मन्दायां कि मंदगति के अर्थ में चुप धातु होती है ओ एवं वा अस्तु इति। अस्तु। तर्हि शीघ्रम् इति अर्थः कुतः इति चेत् तत्र विरुद्धलक्षणा भवति खलु। हम्म, श्रुता पूर्वं विरुद्धलक्षणा एकस्मिन् दिवसे आगता आसीत् मध्ये। पुनः वदतु महोदय कृपया। विरुद्धलक्षणा काचित् भवति खलु। नाम शब्दस्य अर्थः यथा भवति ततः विपरीतार्थः एव स्वीक्रियते। एवं चुप श्रूयते वा? आम् आं सम्यक् श्रूयते। तर्हि चुप इत्यस्य मन्दार्थः अस्ति चेत् तस्य विपरीतार्थः एव स्वीक्रियते। अतः एतादृशस्थलेषु धातूनाम् अनेकार्थत्वं स्वीकरणीयम् अथवा विरुद्धलक्षणया अर्थनिर्वाहः करणीयः इति चिन्तयामि। कलप्रत्ययेन तु शीघ्रार्थः न बोध्यते। तथा नास्ति एव। अतः कदाचित् किं भवति प्रकृतिप्रत्यययोः यः अर्थः सः अर्थः लक्ष्ये लक्ष्यार्थेन सह साम्यं भजेता इति नापि भवति। बहुत्र अस्ति तथा। क्वचित् धातूनाम् अनेकार्थत्वम् इति सिद्धान्तः अस्ति तथा वा निर्वाहः करणीयः। क्वचित् विरुद्धलक्षणा इति आलङ्कारिकाः यथा वदन्ति तथा प्रचलनीयम्। हाँ, विरुद्धलक्षणा पठिता आसीत्। तत्र देवानां नाम राक्षसानां नामसु आगतं पुण्य आत्मा किमपि आगतम् आसीत् खलु। पुण्यजनः राक्षसनामसु पुण्यजनः इति नाम आम् आं आगतमासीत् खलु। महोदय आं तर्हि सत्यं महोदय। राक्षसः कदापि पुण्यजनः भवितुम् अर्हति वा इति तत्र विरुद्धलक्षणा स्वीकृता। अतः एवम् अत्रापि निर्वाहं कुर्वन्तु। अन्य सर्कास्टिक् इति अर्थे वदामः वयम्। कस्मिन् अर्थे? कस्मिन् अर्थे? आङ्ग्लभाषायां विपरीतार्थं वदामः तत्र सर्कास्टिक् इति अर्थे तत्र कः शब्दः? विरुद्धवाक्यं सङ्कष्टः। सर्कास् न सर्कास्टिक् आङ्ग्लभाषायां महोदय तत्र वदतु विपरीत मां वाचयतु एकवारं। ओ सर्कास्टिक् इति तु सर्कस्टिक्। अच्छा, सर्कस्टिक्। yes, हम्म। सर्कस् किञ्चित् ज्ञातवान् एतावता। न स्टिक् तत्र इतोपि योजनीयम्। नास्ति महोदय। अस्तु।
सर्कस्टिक् यस् अस्तु उत्तमम्। हाँ जी, अन्यः कोऽपि प्रश्नः मान्यः? आम् आम् महोदय महोदय अत्र अस्मिन् शब्दस्य विषये अन्तिमं पङ्क्ति महोदय नपुंसको त्वं तु शीघ्रे स्यात् वाच्यवत् तरले चले इत्युक्ते किम्? तरलार्थे चले अर्थे नाम वाच्यवत् तरले यत् चलं किमपि तरलम् अस्ति, यत् किमपि चलायमानम् अस्ति, चलं चलकंपने, वो जो चलायमान वस्तु है वो अगर तरल है तो वाच्य की तरह उसका जो है लिंग हो जाएगा इति अस्य अभिप्रायः। इतोपि विशेषः तु चिन्तनीयः महोदय। सामान्य उपरिष्टात् अभिप्रायः एषः मया गृहीतः। मेदिनीकोशस्य एषः श्लोकः अस्ति, क्रमेण तर्हि तत्र विस्तरेण इतोपि विस्तरार्थं तत्र द्रष्टुं शक्नुमः। अस्तु महोदय पुनः महोदय अग्रिमम् अपि विलम्बते स्म हा, विलम्बं इति करोति स्म कोऽर्थः? इत्यर्थः। विलम्बं करोति आम्, अस्तु तथा। महोदय अस्तु मंद इत्युक्ते केवलं स्लो इति वा आम्। चुपचाप खिसकना इति अपि अस्ति खलु? चुपचाप भवती हिंदीं सम्यक् जानाति इति चिन्तयामि। चुपचाप खिसकना कदा कदाचित चुप कभी कभी चुपचाप खिसकना भी जल्दी हो जाता है ना। खिसकना तदेव साइलेंट अर्थः है। अत्र नहीं नहीं नहीं, चपलः। हाँ, खिसना साइलेंट है, पर वो खिसकना धीरे से होता है ऐसा नहीं, खिसकना भी जल्दी से हो जाता है ना। हाँ, तादृशः अर्थः अपि भवितुम् अर्हति। अस्तु अस्तु, सम्यक्। अन्यत् मान्यः? महोदय साररूपेण एते सर्वे शब्दाः नपुंसकलिङ्गे हाँ, इत्येव। शीघ्रार्थे, आम् आम्। अस्तु अस्तु लिङ्गान्तरे भिन्नार्थे सन्ति। लिङ्गान्तरे भिन्नार्थः आ, सम्यक्। अन्यः कोऽपि प्रश्नः मान्यः? किमस्ति महोदय अन्ते उक्तवान् लिङ्गान्तरे किमस्ति? अन्येषु लिङ्ग लिङ्गेषु चेत् तस्य अर्थः भिन्नः अर्थः भिद्यते। भवति। भिन्नः अर्थः भवति। अस्तु हम्म। अस्तु। परन्तु अत्र चपलः चपला इति विशेषणं भवितुम् अर्हति किल? विशेषणशब्दः अपि भवितुम् अर्हति किल? हाँ, उक्तं खलु पारदे मीने च। हा हा। चपलः नाम कोऽर्थः? मीनः पुल्लिङ्गे चेत्। हम्म। चोरकः, प्रस्तान्तरं किमपि तादृशाः अर्थाः भवन्ति। अस्तु अस्तु महोदय महोदय। प्रस्तारन्त्रे इत्युक्ते को अर्थः? प्रस्तार प्रस्तरान्तरे, प्रस्तरं प्रायः पाषाणः भवति वा, अन्यः पाषाणः प्रस्तरम् इति किमपि स्यात्। कोशान्तरं पश्यतु, न जानामि। प्रस्तरम् अस्तु इत्यस्य विषये तु जानामि। प्रस्तरं, प्रस्तरस्य अन्तरं, प्रस्तरान्तरं तादृशं वा किमपि विवक्षितं स्यात्, मेदिनीकोशः द्रष्टव्यः। अस्तु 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 धन्यवादः। अन्यत् तर्हि मङ्गलं कुर्मः। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीरा सश्रिये चामृताय च। बहु उत्तमं, भवन्तः आगच्छन्ति कक्षाम् इति हर्षस्य विषयः। परन्तु खेदकारणात् नाम व्यस्तताकारणात् अहम् अर्धघण्टामेव अद्यत्वे दातुं शक्नुवन् अस्मि। कदाचित् अग्रे यदा समयः भविष्यति अधिकमपि पठिष्यामः। भवतु, एतावद् वा चलति, एकः श्लोकः वा भवतु, भवतां सहयोगेनैव एतत् सर्वं। तर्हि एषः कः पाठः? पञ्चषष्टितमः वा? चतुष्षष्टितमः पाठः, पञ्चषष्टितमः च चतुष्षष्टिः। श्लोकः सम्पन्नः। अग्रिमकक्षायाम् अग्रिमं पद्यमादाय उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः, भवद्भ्यः श्रोतृभ्यः मान्यः। शुभदिनम्। धन्यवादः।